शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुजये गोपवधूटीदुकोलचौराज तस्मै कृष्णाय नमः। संसारमिहिरोऽस्य बीजाय चूडामणीकृतविधुर्बलयीकृतवासुदेव भवो भवतु भव्याजलीलाताण्डवपण्डितः। लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलाम्बुधौ विधुरेव श्रीगौरवास्याम्बुजात् ज्ञात्वा शेषं वितेर्सिद्धान्तमुक्तावलीगूढार्थान् स्तनुते यथामति महादेवः परेषां मुदे। तर्हि इदानीं किं सिद्धान्तव्याप्तो हेतुसमानाधिकरणाभावप्रतियोगितानवच्छेदकं यत् साध्यतावच्छेदकम् इत्येतावत्पर्यन्तम् आगतम्। तत्र मतान्तरमुक्तं तत्रापि स्वारस्यं नास्ति इत्यादिकं जातम्। इदानीं हेत्वधिकरणत्वं केन रूपेण केन सम्बन्धेन वा केन रूपेण इत्यस्य हेत्वधिकरणं हेतुतावच्छेदकविशिष्टाधिकरणं वाच्यं तेन द्रव्यं गुणकर्माण्यत्वविशिष्टसत्त्वादित्यादौ शुद्धसत्ताधिकरणगुणादिनिष्ठाभावप्रतियोगित्वेऽपि द्रव्यत्वस्य नाव्याप्तिः। विशिष्टं शुद्धान्नादरिच्यते इत्यनेन विशिष्ट शुद्धा शुद्धसत्तातः नादरिच्यते यतः शुद्धसत्तायाः अधिकरणं गुणः तत्र द्रव्यत्वं नास्ति इत्यभावः। अतः तादृशाभावीय प्रतियोगिता अवच्छेदकमेव द्रव्यत्वत्वम् इति रूपसाधितावच्छेदकं भवति इत्यव्याप्तिः। तत्र आशंका न च विशिष्टनिरूपिताधिकरणतायाः हेतुतावच्छेदकसम्बन्धत्वे कथं तेन सम्बन्धेन सत्ताधिकरणं गुणः। तर्हि इदानीम् अत्र आशंकायाः तात्पर्यं किमित्युक्तौ हेतुतावच्छेदकसम्बन्धेन हेत्वधिकरणम् इत्युक्तावेव प्रकृते अव्याप्तिर्वार्यते। किमस्ति द्रव्यं गुणकर्माण्यत्वविशिष्टसत्त्वात् इति प्रकृते हेतुः। तर्हि अत्र शुद्धसमवायः न हेतुतावच्छेदकसम्बन्धः। किमर्थम् इति चेत् शुद्धसमवायश्चेत् हेतुतावच्छेदकसम्बन्धः व्यभिचारित्वं स्यात् हेतोः। किमर्थं विशिष्टं शुद्धान्नातिरिच्यते इति शुद्धसत्तायां द्रव्यत्वाभाववद् गुणनिरूपितवृत्तित्वस्यैव सत्त्वात् समवायसम्बन्धेन गुणनिरूपितवृत्तित्वस्यैव सत्त्वात् तत्र समन्वयः एव तर्हि तत्र व्यभिचारित्वमेव स्यात्। तर्हि तत्र हेतुतावच्छेदकसम्बन्धः कः इत्युक्तौ हेतुतावच्छेदक नाम विशिष्टसत्तानिरूपित अधिकरणता एव प्रकृते हेतुतावच्छेदकसम्बन्धः। विशिष्टसत्तानिरूपित अधिकरणत्वम् इत्येव हेतुतावच्छेदकसम्बन्धः। तेन सम्बन्धेन सत्तायाः अधिकरणं किं भवति द्रव्यमेव भवति। तर्हि अनेन सम्बन्धेन चेत् तत्र व्यभिचारः नास्ति इत्यतः हेतुतावच्छेदकसम्बन्धेन हेत्वधिकरणत्वम् इत्युक्तावेव द्रव्यं गुणकर्माण्यत्वविशिष्टसत्त्वादित्यत्र विशिष्टसत्तानिरूपित अधिकरणत्वरूप हेतुतावच्छेदकसम्बन्धेन शुद्धसत्तायाः वा भवतु विशिष्टसत्तायाः वा भवतु अधिकरणं तु द्रव्यमेव भवति न तु गुणादिः। तत्र च विद्यमानः अभावः गुणत्वाद्यभावः तादृशाभावीयप्रतियोगिता अनवच्छेदकमेव द्रव्यत्वत्वरूपसाध्यतावच्छेदकं भवति। इति कृत्वा एव अव्याप्तिवारणसम्भवे कुतः प्रकृते किं तथा निवेशनम् इति आशंका। तर्हि आशंकायाः समाधानं किमुच्यते इत्युक्तौ व्यभिचारित्वं नाम पूर्वं किमुक्तं साध्याभावनिरूपितवृत्तित्वं खलु। साध्याभावनिरूपितहेतुतावच्छेदकसम्बन्धावच्छिन्नवृत्तित्वम् इति खलु उक्तं। वस्तुगत्या तावत्पर्यन्तं न वक्तव्यं परं साध्याभावनिरूपितहेतुतावच्छेदकसम्बन्धावच्छिन्नवृत्तितावच्छेदकं यत् हेतुतावच्छेदकम् इति हेतुतावच्छेदकपर्यन्तं गन्तव्यं। तर्हि तथा स्वीकुर्मश्चेत् द्रव्यं विशिष्टसत्त्वादित्यत्र द्रव्यत्वाभाववद् गुणादिनिरूपित हेतुतावच्छेदकसम्बन्धानां समवायसम्बन्धावच्छिन्नवृत्तिता अवच्छेदकं विशिष्टसत्तात्वं न भवति। नावगतम्। तत्र कथं व्यभिचारः इत्युक्तं शुद्धसमवायसम्बन्धश्चेत् हेतुतावच्छेदकसम्बन्धः। तर्हि तत्र व्यभिचारः इत्युक्तं किमर्थं द्रव्यत्वाभाववत् गुणादिनिरूपितसमवायसम्बन्धवच्छिन्नवृत्तित्वस्यैव शुद्धसत्तायां सत्त्वात् इत्युक्तम्। किन्तु वृत्तित्वपर्यन्तं न प्रकृते व्यभिचारपदार्थः परं वृत्तितावच्छेदकं यद् हेतुतावच्छेदकम् इत्येतावत्पर्यन्तम् अपेक्षते। तादृशहेतुतावच्छेदकवत्वं व्यभिचारः। इदानीं हेतुतावच्छेदकं किं विशिष्टसत्तात्वं गुणकर्माण्यत्वविशिष्टसत्तात्वम्। इदं विशिष्टसत्तात्वं किं गुणादिनिरूपित समवायसम्बन्धावच्छिन्नवृत्तितावच्छेदकं भवति वा?
तावच्छिन्न वृत्ति तावच्छेदकं शुद्धसत्तात्वमेव भवति, न तु गुणकर्माण्यत्वविशिष्टसत्तात्वं न भवति। तर्हि किं जातं? तर्हि व्यभिचारः नाम केवलं वृत्तित्वपर्यन्तं न, किन्तु वृत्तितावच्छेदकं यद्धेतुतावच्छेदकं तद्वत्वम् इत्येतावत्पर्यन्तं वक्तव्यं। तादृशश्च व्यभिचारः शुद्धसत्तायां नास्ति। अतः किं जातं? समवायसम्बन्धः एव प्रकृते हेतुतावच्छेदकसम्बन्धः, एवञ्च समवायसम्बन्धेनैव प्रकृते वक्तव्यं। तर्हि द्रव्यं गुणकर्माण्यत्वविशिष्टसत्त्वादित्यत्र विशिष्टं शुद्धान्नातिरिच्यते इत्यनेन हेतुः इति शब्देन केवलं सत्तायाः अपि ग्रहणं सम्भवति। तस्य समवायसम्बन्धेन अधिकरणं गुणादिः इति कृत्वा पूर्वोक्तरीत्या अव्याप्तिस्तदवस्थैव। अतः तद्वारणार्थं हेतुतावच्छेदकविशिष्टाधिकरणत्वम् इत्येव, हेतुतावच्छेदकविशिष्टहेत्वधिकरणत्वम् इत्येव वक्तव्यम्। अवगतम्? न च विशिष्ट निरूपित अधिकरणतायाः हेतुतावच्छेदकसम्बन्धत्वे कथं तेन सम्बन्धेन सत्ताधिकरणं गुणः? विशिष्ट अधिकरणता नाम विशिष्टसत्तानिरूपिता अधिकरणता अथवा विशिष्टसत्तानिष्ठाधेयतानिरूपिता अधिकरणता इत्येव हेतुतावच्छेदकसम्बन्धः। तेन सम्बन्धेन सत्तायाः अधिकरणं तु द्रव्यमेव, न तु गुणः इति। गुणः एव न भवति तर्हि अव्याप्तिप्रसक्तिरेव नास्ति। समवायस्य तथात्वेति किमर्थम् एवं रीत्या स्वीकर्तव्यम्? अयमेव प्रकृते हेतुतावच्छेदकसम्बन्धः, न तु समवायः इति चेत् समवायस्य तथात्वे नाम हेतुतावच्छेदकसम्बन्धत्वे तु द्रव्यत्वे साध्ये विशिष्टसत्तायाः व्यभिचारित्वात्। किमर्थं? समवायसम्बन्धः यदि हेतुतावच्छेदकसम्बन्धः तर्हि द्रव्यं विशिष्टसत्त्वादित्यत्र तु हेतुः व्यभिचारी। द्रव्यत्वाभावात् गुणादिनिरूपित समवायसम्बन्धः च निवृत्तित्वस्य शुद्धसत्तायां सत्त्वात्, शुद्धसत्ताभिन्नविशिष्टसत्तायामपि सत्त्वात्। अतः तद्वारणार्थं हेतुतावच्छेदकसम्बन्धः विशिष्टनिरूपिताधिकरणता। अनेन सम्बन्धेन तु द्रव्यत्वाभावात् गुणादिनिरूपितवृत्तित्वं सत्तायां नास्ति। विशिष्टसत्तानिरूपिताधिकरणता सम्बन्धेन गुणादिनिरूपितवृत्तित्वं न सम्भवति इति कृत्वा एव तत्र व्यभिचारः न सम्भवति। अतः येन सम्बन्धेन व्यभिचारः न सम्भवति स एव सम्बन्धः हेतुतावच्छेदकः। अन्यमान् धूमादित्यत्रापि यदि समवायः यदि हेतुतावच्छेदकसम्बन्धः स्यात् तर्हि वन्यभावात् धूमावयवनिरूपितवृत्तित्वम् एव धूमे वर्तते। अतः कः हेतुतावच्छेदकसम्बन्धः इत्युक्तौ येन सम्बन्धेन व्यभिचारित्वं न सम्भवति हेतोः स एव सम्बन्धः हेतुतावच्छेदकत्वेन अभिप्रेतः इति वक्तव्यं। तर्हि सः सम्बन्धः प्रकृते विशिष्टनिरूपिताधिकरणता इत्येव सम्बन्धः इति वक्तव्यं। सत्त्वात् व्यभिचारित्वात् तत्र अव्याप्त्यभिधानम् असङ्गतम्। अव्याप्तिः इति कुत्र वक्तव्यं? व्याप्तिलक्षणस्य अव्याप्तिः इत्यस्य अभिप्रायः कः? लक्ष्ये खलु लक्षणस्य असत्त्वे अव्याप्तिः। लक्ष्यं किं? सद्धेतुरेव लक्ष्यं। तर्हि अयं असहेतोः व्यभिचारित्वात् व्यभिचारिहेतोः लक्षणासत्त्वे अव्याप्तिः इति कथनं व्यर्थं खलु। व्यभिचारिहेतुः प्रकृते लक्ष्यमेव न भवति। तर्हि अलक्ष्यत्वादेव तत्र अव्याप्त्यभिधानम् असङ्गतम्, अतः नापेक्षते इत्यत्र परिवस्तुम् इति वाच्यम्। साध्याभाववद् वृत्तितावच्छेदकहेतुतावच्छेदकस्यैव व्यभिचारित्वात् व्यभिचारपदार्थतया नाम साध्याभावनिरूपितवृत्तितावच्छेदकं यद्धेतुतावच्छेदकं तद्वत्वम् एव व्यभिचारित्वम् अथवा व्यभिचारः इति वक्तव्यम्। शुद्धसमवायसम्बन्धस्य हेतुतावच्छेदकसम्बन्धत्वेपि विशिष्टसत्त्वस्य हेतोर्व्यभिचारित्वाभावात्। यदि केवलसमवायसम्बन्धः हेतुः स्यात् पूर्वोक्तरीत्या पूर्वक्षिप्तरीत्या न व्यभिचारित्वं वक्तुं शक्यते। यतः वृत्तितावच्छेदकं साध्याभावनिरूपितवृत्तितावच्छेदकं हेतुतावच्छेदकीभूतविशिष्टसत्तात्वं न भवति इत्यतः शुद्धसमवायसम्बन्धः एव प्रकृते हेतुतावच्छेदकसम्बन्धः। तेन सम्बन्धेन तु प्रकृते हेत्वधिकरणत्वं यदि विशिष्य नोच्यते तर्हि द्रव्यं गुणकर्माण्यत्वविशिष्टसत्त्वादित्यत्र अव्याप्त्यभिधानम् अस्ति इत्यतः सः ग्रन्थः युज्यते नाव्याप्तिरिति जातम्। तर्हि इदानीम् अत्र हेत्वधिकरणं हेतुतावच्छेदकविशिष्टाधिकरणम् इति उक्तं खलु। पुनः उच्यते न च हेतुतावच्छेदकविशिष्टसत्तात्तवविशिष्टसत्त्वस्य गुणे सत्त्वात्। किमर्थं? हेतुतावच्छेदकविशिष्ट अधिकरणत्वम् इत्यस्य यथाश्रुतार्थः कः भवति? हेतुतावच्छेदकविशिष्ट निष्ठ आधेयतानिरूपित अधिकरणत्वम् इत्यर्थो भवति। तर्हि हेतुतावच्छेदकं गुणकर्माण्यत्वविशिष्टसत्तात्वं तद्विशिष्टं किं? सत्त्वं। तच्च सत्त्वं विशिष्टं शुद्धान्नातिरिच्यते इति शुद्धसत्तातः अभिन्नं।
सत्तात्व विशिष्ट सत्ता शुद्ध सत्तातः नातिरिच्यते इति कृत्वा सत्तायाः अधिकरणं पुनः गुणः पुनः व्याप्तिः तदवस्थैव खलु तर्हि एतन्निवेशनेन कथं तत्र अव्याप्तिवारणं भवति इति यथाश्रुतं स्वीकृत्य प्रश्नः न च हेतुतावच्छेदक विशिष्टसत्तात्व विशिष्टसत्त्वस्य गुणे सत्त्वात् इत्यस्य कथं गुण किं विशिष्टं शुद्धान्नातिरिच्यते एतन्न्यायेन गुणे सत्त्वात् सत्वात् एवं विवक्षणेऽपि कथम् अव्याप्तिपरिहारः इति वाच्यं तर्हि अव्याप्तिः कथं वा परिह्रियते इति चेत् उच्यते हेतुतावच्छेदक विशिष्टाधिकरणत्वम् इत्यस्य अभिप्रायः कः इत्युक्तौ हेतुतावच्छेदक धर्मावच्छिन्नाधेयतानिरूपित अधिकरणत्वम् इत्यर्थः तथा च हेत्वधिकरणत्वम् इत्यस्य अभिप्रायः कः हेतुतावच्छेदक धर्मावच्छिन्न हेतुतावच्छेदक सम्बन्धावच्छिन्नाधेयतानिरूपित अधिकरणत्वम् इत्येव अर्थः तथा च गुणकर्माण्यत्वविशिष्ट सत्तात्वावच्छिन्नाधेयतानिरूपित अधिकरणत्वं तु कथञ्चिदपि गुणेन सम्भवति हेतुतावच्छेदक आवच्छिन्न निरूपिताधिकरणत्वस्य विवक्षितत्वात् नाम विशिष्टसत्तात्वस्य गुणनिष्ठ अधिकरणता निरूपिताधेयता अनवच्छेदकतया तदवच्छिन्न निरूपिताधिकरणत्वस्य गुणे अभावात् गुणनिरूपिताधिकरणता गुणनिष्ठ अधिकरणता निरूपिताधेयता अनवच्छेदकत्वात् एवं खलु गुणनिष्ठाधेयता निरूपित अधिकरणता अवच्छेदकत्वं विशिष्टसत्तात्वस्य नास्ति अतः एव विशिष्टसत्तात्वावच्छिन्नाधेयता निरूपिताधिकरणत्वमपि न सम्भवति तुल्यवित्तिविद्यतया न सम्भवति इत्यतः तत्र अव्याप्तिपरिहारः सम्भवति तर्हि अन्ते गत्वा किम् आगतं हेतुतावच्छेदक धर्मावच्छिन्नाधेयता निरूपित अधिकरणत्वम् इत्यत्र पर्यवसितं जातं तदुत्तरं हेतुतावच्छेदक संबंधेन हेत्वधिकरणत्वं बोध्यं तेन समवायेन धूमाधिकरण तदवयव निष्ठाभाव प्रतियोगित्वेपि वह्नेर्नाव्याप्तिः जातम् इदं सर्वं तत्र मूले एव उक्तमस्ति मुक्तावल्यां तत्र किमपि वक्तव्यं नास्ति अभावश्च प्रतियोगि व्यधिकरणो बोध्या तेन कपिसंयोगी एतद्वृक्षत्वादित्यादौ मूलावच्छेदेन एतद्वृक्ष कपिसंयोगाभाव प्रतियोगित्वेपि कपिसंयोगस्य नाव्याप्तिः न च प्रतियोगि व्यधिकरणत्वं न प्रतियोगि व्यधिकरणः वैयधिकरण्यं साध्याभावे निवेशनीयं तर्हि प्रतियोग वैयधिकरण्यं किम् प्रतियोग्यधिकरण आवृत्तित्वं वा यदि प्रतियोग्यनधिकरणवृत्तित्वम् इति स्वीक्रियते तदा तथैव अव्याप्तिः किमर्थं प्रतियोगिनः कपिसंयोगस्य अनधिकरणे गुणादौ वर्तमानः यः कपिसंयोगाभावः तस्यैव मूलावच्छेदेन वृक्षे सत्त्वात् यदि तु प्रतियोग्यधिकरण आवृत्तित्वम् इति निवेश्यते तदा संयोगी सत्त्वात् संयोगी सत्त्वादित्यादौ अतिव्याप्तिः संयोगी सत्त्वादिति असद्धेतुः किमर्थं संयोगाभाववति गुणादौ अपि सत्त्वस्य सत्त्वात् तर्हि इत्यादौ अतिव्याप्तिः किमर्थं सत्तायाः अधिकरणे गुणादौ नाम प्रतियोगी अधिकरण आवृत्तिः इति खलु प्रतियोगी सत्ताधिकरणे गुणादौ यः संयोगाभावः तस्य सत्त्वात् नाम हेत्वधिकरणवृत्तिः यः अभावः संयोगाभावः तस्य प्रतियोग्यधिकरण द्रव्यवृत्तित्वात् अतः तर्हि किं भवति हेतुसमानाधिकरणः यः प्रतियोग्यधिकरण आवृत्तिः अभावः इति वक्तव्यम् तर्हि संयोगी सत्त्वादित्यत्र वस्तुगत्या सः अभावः हेतुसमानाधिकरणः साध्याभावः तादृशाभावीय प्रतियोगितावच्छेदकमेव साध्यतावच्छेदकं भवति इति अतिव्याप्तिर्नास्ति इति वक्तव्यं किन्तु किं भवति इदानीं सत्त्वं हेतुः सत्त्वाधिकरणगुणादौ विद्यमानः यः संयोगाभावः सः प्रतियोगीभूत संयोगस्य अधिकरण द्रव्यादिवृत्तिरेव तर्हि प्रतियोग्यधिकरणवृत्तिरेव प्रतियोग्यधिकरण आवृत्तिः यः भावः उदासीनः भावः तादृशाभावीय प्रतियोगिता अनवच्छेदकमेव संयोगत्वरूपं प्रकृते साध्यतावच्छेदकं भवति इति पुनः अतिव्याप्तिरप्यस्ति अतः किमुच्यते प्रकृते प्रतियोग्यनधिकरणवृत्तित्वं चेत् पुनः अव्याप्तिः कपिसंयोगे एतत्पृक्षत्वात् इत्यत्र प्रतियोग्यधिकरण आवृत्तित्वम् इत्युच्यते चेत् संयोगी सत्त्वात् इत्यत्र अस्ति खलु इति उक्तमस्ति अत्र अतः तथैव तदवस्थैव नाम प्रतियोग्यनधिकरणवृत्तित्वम् इति यदि निवेश्यते तर्हि कपिसंयोगे एतद्वृक्षत्वादित्यत्र अव्याप्तिः तदवस्थैव तथैव नाम तदवस्थैव तस्यैव वृक्षे इति तस्यैव वृक्षः इति नाम अधिकरणभेदेन अभावभेद अनभ्युपगमादिति भावः नाम प्रतियोग्यनधिकरणं नाम संयोगस्य अनधिकरणं गुणादिः गुणादौ विद्यमानः यः संयोगाभावः मूलावच्छेदेन किं वृक्षे अस्ति इति उक्तम्
तर्हि इदम् अधिकरणभेदेन अभावभेदः यदि अङ्गीक्रियते, अन्यथा गुणे विद्यमानः कपिसंयोगाभावः वृक्षे कथं भवति? तर्हि अधिकरणभेदेन अभावभेदः नाङ्गीक्रियते इति मतानुसारेण सः ग्रन्थः अस्ति इति ज्ञातव्यम् इति पूरयति। अधिकरणभेदेन अभावभेद अनभ्युपगमात् इति भावः। प्रतियोग्यधिकरण अवृत्तित्वं प्रतियोग्यधिकरण वृत्तिभिन्नत्वं नाम प्रतियोग्यधिकरण अवृत्तित्वम् इत्यस्य अर्थम् इति चेत् किमुच्यते इति चेत् हेत्वधिकरणे प्रतियोग्यधिकरणवृत्तित्व विशिष्टस्य विवक्षितत्वात् नाम हेत्वधिकरणे प्रतियोग्यनधिकरणवृत्तित्व विशिष्टः यः साध्याभावः इत्यर्थः विवक्षितत्वात् प्रतियोगि व्यधिकरणपदेन विवक्षितत्वात् इत्यर्थः। तर्हि पुनराशङ्का नन्वेवं हेतुसमानाधिकरणे इत्यस्य वैयर्थ्यं सत्तावान् जातेरित्यादौ सत्ताद्यभावस्य निरुक्तप्रतियोगी वैयधिकरण्याभावात् अव्याप्तिविरहात् इत्यतः नाम प्रकृते किमुच्यते हेतुसामानाधिकरण्यम् इति किमर्थं वक्तव्यं तर्हि? नाम यदि हेतुसामानाधिकरण्यं प्रतियोग्यनधिकरणवृत्तित्वम् इति विशेषणद्वयमपि यदि साध्याभावे निवेश्यते तर्हि हेतुसामानाधिकरण्यम् इति व्यर्थम्। किमर्थम् इति चेत् सत्तावान् जातेः इत्यत्र प्रतियोगि वैयधिकरण्यस्य अप्रवेशे तर्हि आदौ प्रतियोगिवेधिकरण्यं नास्ति हेतुसामानाधिकरण्यं च नास्ति इति चेत् सत्तावान् जातेरित्यत्र अव्याप्ति स्यात्। कुत्र अभावः? यः कश्चित् अभावः साध्याभावः सम्भवति, सत्तावान् जातेरित्यत्र सत्ताभावः, तादृशाभावीय प्रतियोगिता अवच्छेदकमेव साध्यतावच्छेदकं भवति इत्येतद्वारणाय हेतुसामानाधिकरण्यम् इत्यभावे विशेषणं देयम् इति उक्तम्। इदानीं हेतुसामानाधिकरण्यम् अन्वेष्य प्रतियोग्यनधिकरणवृत्तित्वम् इति निवेश्यते चेत् सत्ता प्रतियोगी सत्तारूप प्रतियोगिनः अनधिकरणं सामान्यादि तद्वृत्तिः न भवति सत्ताभावः। तर्हि प्रतियोग्यनधिकरणवृत्तिः यः भावः तादृशाभावीय प्रतियोगिता अनवच्छेदकम् इत्युक्तावेव सत्तावान् जातेरित्यत्र न हेतुसामानाधिकरण्यस्य यत्र सार्थक्यम् अव्याप्यवारणार्थं वक्तव्यं तत्सार्थक्यं प्रतियोग्यनधिकरणवृत्तित्वम् इति निवेश्यते चेदेव वार्यते तर्हि हेतुसामानाधिकरण्यम् इति व्यर्थं खलु इति आशंका। नन्वेवं हेतुसामानाधिकरणेत्यस्य वैयर्थ्यं सत्तावान् जातेरित्यादौ सत्ताभावस्य सत्ताद्यभावस्य निरुक्तप्रतियोगि वैयधिकरण्याभावादव्याप्तिविरहादित्यतः स्वप्रतियोग्यनधिकरणेति। तर्हि अस्य अर्थः कः इत्युक्तौ स्वप्रतियोग्यनधिकरणीभूतहेत्वधिकरणवृत्तिभावे इति निष्कर्षः। तर्हि स्वप्रतियोग्यनधिकरणं यद्धेत्वधिकरणं तादृशाधिकरणनिरूपितवृत्तिर्यः भावः तादृशाभावीय प्रतियोगितानवच्छेदकं यत् साध्यतावच्छेदकम् इति प्रकृते निष्कृष्टार्थः। अतः हेतुसामानाधिकरण्यं विशिष्य न निवेश्यते, प्रतियोग्यनधिकरणे हेत्वधिकरणत्वं निवेश्यते इति प्रकृते अर्थः। निष्कर्षः प्रतियोगि व्यधिकरण हेतुसमानाधिकरणाभावेत्यन्तस्य निष्कर्षः। कस्य भागस्य निष्कर्षः? तथा च हेतुसमानाधिकरणत्व विशेषणबलादेव तादृशप्रतियोगवैयधिकरण्य लाभात् न तद्वैयर्थ्यम् इति भावः। तर्हि हेतुसामानाधिकरण्यम् इत्यनेनैव प्रतियोगिव्यधिकरणः अभावः इत्य वैयधिकरण्यमपि अर्थात् लभ्यते इति कृत्वा न क्लेशः इति। इदानीं प्रतियोग्यनधिकरणत्वं च पुनः उक्तं। प्रतियोग्यनधिकरणत्वं यदस्ति तत् प्रतियोगितावच्छेदकावच्छिन्नानधिकरणत्वम् इति वक्तव्यम्। अन्यथा विशिष्टसत्तावान् जातेरित्यादौ शुद्धसत्ता विशिष्ट इदानीं विशिष्टसत्ता साध्यं केवलं यदि प्रतियोग्यनधिकरणम् इत्युच्यते तर्हि शुद्धसत्ता अपि स्वीकर्तुं शक्यते प्रतियोगिशब्देन। तदनधिकरणं हेत्वधिकरणीभूतगुणः तद्वृत्तिः यः अभावः साध्याभावः विशिष्टसत्ताभावः इत्यादौ जात्यधिकरणगुणादौ विशिष्टसत्ताभाव प्रतियोगी सत्ताधिकरणत्वस्य सत्त्वेपि न क्षतिः। तथा च
विशिष्टसत्ताभावः न प्रतियोगिव्यधिकरणः। नाम एवं निवेश्यते चेत् विशिष्टसत्ताभावः प्रतियोगितावच्छेदकावच्छिन्न प्रतियोग्यनधिकरण हेत्वधिकरणवृत्तिर्न, अथवा तर्हि अभावान्तरप्रतियोगितायाश्च सः अनवच्छेदकमेव। तर्हि प्रतियोगितावच्छेदक आवच्छिन्न प्रतियोग्यनधिकरण हेत्वधिकरणवृत्तिर्यः अभावः उदासीनाभावः अभावान्तरं, तादृशाभावान्तरप्रतियोगिता अनवच्छेदकमेव विशिष्टसत्तात्मरूपं साध्यतावच्छेदकमिति कृत्वा तत्र अव्याप्तिर्वारणं सम्भवति न इति इति न न न न न अत्र किञ्चित् इदम् उक्तम्। इदानीं पश्यतु, विशिष्टसत्तावान् जातिः इति सद्धेतुर्नास्ति। किमर्थं? गुणकर्माण्यत्वविशिष्टसत्ता केवलं द्रव्ये एव भवति। तर्हि नाम विशिष्टसत्ताभाववति गुणे जाते सत्त्वात् अयं व्यभिचारी। तर्हि इत्यत्र विशिष्टसत्ताभावप्रतियोगी सत्ता अधिकरणत्वेपि नक्षतिः। तर्हि इदानीं केवलं यदि प्रतियोगी विशिष्टसत्ता प्रतियोगी अनधिकरणं सत्यम्। इदानीं किं भवति? प्रतियोगिशब्देन विशिष्टं शुद्धान्नातिरिच्यते इति न्यायेन शुद्धसत्ता स्वीक्रियते। तर्हि प्रतियोग्यधिक अधिकरणमेव द्रव्यगुणकर्मत्रयं भवति। तदनधिकरणं यद्धेत्वधिकरणं जात्यधिकरणमित्येव न प्रसिद्ध्यति। तदनधिकरणं यज्जात्यधिकरणमित्येव न प्रसिद्ध्यति इति कृत्वा प्रतियोगिशब्देन विशिष्टसत्तायाः ग्रहणमेव न सम्भवति, किन्तु उदासीनस्य ग्रहणं। तादृश तदनधिकरणं यद्धेत्वधिकरणवृत्ति अभावः उदासीनाभावः तादृशाभावीय प्रतियोगिता अनवच्छेदकमेव साध्यतावच्छेदकीभूतं तत्र किं विशिष्टसत्तात्वं भवति तदेव अत्र उक्तं। तथा च विशिष्टसत्ताभावः न प्रतियोगिव्यधिकरणः। किमर्थं? प्रतियोग्यनधिकरणहेत्वधिकरणस्यैव अप्रसिद्धेः, किन्तु अभावान्तरमेव तत्। अभावान्तरप्रतियोगितायाश्च अनवच्छेदकमेव विशिष्टसत्तात्वमिति कृत्वा तत्रातिव्याप्तिः। तद्वारणार्थं प्रतियोगितावच्छेदकावच्छिन्न प्रतियोग्यनधिकरणत्वम् इति निवेशनीयम्। तर्हि प्रतियोगितावच्छेदकं विशिष्टसत्तात्वं, विशिष्टसत्तात्वावच्छिन्नाधेयतानिरूपित अधिकरणतावद्भिन्नं सत्ताधिकरणं गुणः, तद्वृत्तिरभावः विशिष्टसत्ताभावः। तादृशाभावीय प्रतियोगिता अवच्छेदकमेव साध्यतावच्छेदकं भवति, न क्रमवच्छेदकम् इति कृत्वा तत्र अव्याप्तिर्वार्यते इति जातम्। भवतु।